गणेशपुराणं क्रीडाखण्ड अष्टमोऽध्यायः नक्रस्य शापमुक्तिः। क उवाच विरजां निहतां श्रुत्वा राक्षसीं बलवत्तराम् उद्धतो धुन्धुरश्चापि राक्षसो बलवत्तरो आगता वाश्रमपदं कश्यपस्य महात्मनः शुकरूपधरो बालो दृष्ट्वा प्रोचेदितिं तदा त्यक्त्वा स्तनं दीयतां मे उभौरन्तुं शुकाविमा सोचेतं खगमो शक्यो भुगयान स्त्रिया क्वचित् अथापि धर्तुं याता चेत् उड्डीयैतो गमिष्यतः कटेरुत्तीर्य जग्राह बालस्तोषेण वत्तद पक्षाघातेन चञ्च्वाच जग्नतोस्तो भृशं च तम् तावदा स्फालयतस्सोऽपि तौ बलेर्न धरातले जहतुस्तो तदा प्राणान् निजरूपधरावुभौ तद्देहभारभीत्या विह्वलिताभवत् भग्नवृक्षो सनिनदो देहो निपतितौ तयोः गव्यूतिमात्रं तौ दृष्ट्वा दितिस्तं पुनरग्रहीत् शरीरे ददृशे तेन मुनिना विस्तृते तयोः चित्वा ददाहतौ लोकः काष्ठसञ्चययो गतः चकाराद्भुतशान्तिं च बालकाभ्युदयेच्छया आश्चर्यं परमं चक्रे शिशोर्दृष्ट्वा पराक्रमम् उवाच परमप्रीतो धितिं पुत्रयुतां तदा यौनदेवेन शक्रेण न हतो राक्षसेश्वरो शुकरूपधरावेतो लीलया शिशूनाहतो अदितिं च चुकोपासो किमर्थं मोचितस्त्वया रक्षितो जगदीशेन क्वायुष्यं नास्य विद्महे अविस्मरो रक्षणीयो बालोऽयं यत्नतः सति कथं च निहतावेतो गिरिसारो निशाचरस्थलमिदं कथं जीवेच्चोषुर्मम क उवाच उक्त्वा परस्परं तौ तु स्नाप्य बालं तथाविधं स्नात्वा सुषोपतुस्तत्र दम्पतिविस्मयान्वितो ततश्चतुर्थे वर्षे स स्वाश्रमात् परतो ययो कासारं जलजैर्युक्तं नक्रमत्स्यगणैर्युतम् तमालवृक्षसरल जम्बाम्रपणसान्वितं नानावृक्षलताकीर्णं फलपुष्पसुशोभितम् नानापक्षे गणाकीर्णं नानामुनिगणान्वितम् अतिस्वच्छ जलं रम्यं सुजनस्येव मानसम् व्यतिपाते सोमवत्यां स्नातुं तत्रागमद्दितिः उपवेश्य स्वकम्बालम् आकण्ठं जलगाभवत् बाल उड्डीयतां गन्तुं जलमध्ये पपातः चिक्रीडस जले यावत् तावन्न क्रोधधारतम् धावेति जनने चक्रोश जलमध्यगाम् आगत्य जननी बालं गृहीतुं नैव चाशकत् आकृष्यते जले तेन जनन्या बहिरेव सः स नक्र
चक्रबालसहितां दूरे दूरे चकर्षः बालो वदत् ततस्तां स न मोच्योऽहं सुतस्त्वया सह त्वया सहैवाहं हरिष्येन बलं मम दृष्ट्वा स बालामाकण्ठमग्नां तां विह्वलाम्भृशं निष्कासितुं भलाचिष्या उड्डीय पतिता वने तस्मात् बलवतो नक्रात्येऽपि शक्ता न चाभवन् ततोऽत्यन्तं बलं तस्ये दर्शयामास बालकः लीलयैव तदा नक्रं पृथिव्यां जलतोक्षिपत् वायुर्यथा फलं पक्वं ग्रावाणं बालको यथा शरीरं दृश्यते तस्य विशीर्णं पतितं भुवि गतचेष्टं गतप्राणं योजनायतमद्भुतम् स बाला सह शिष्यैः सा मुदं प्राप्तादितिस्तदा तत दिव्यवपुश्चित्र गन्धर्वस्तमोवाचः अहमासं पुरा राजा गन्धर्वाणां गजानन विवाहे सर्वगन्धर्वा मम गेहमुपगताः पूजिता परया भक्त्या न भृगु पूजितो मया वैवाहिकानि कार्याणि कुर्वता कुपितो मुनिः शशाप मां नक्रवरो भविष्यसि सरोगतः समाकर्ण्य मुने शापम् उपशापं तमर्थयम् ततो भृगुरुवाचेत्तं यदा कश्यपनन्दनः गजानन स्पृशे त्वां तु तदा स्वं वपुराप्स्यसि इदानीम् असि विज्ञोतो बालरूपी गजाननः त्वमेव जगतां नाथ कर्ता पातापहारकः निर्गुणो निरहङ्कारः सदसत्कारणं परम् नानावतारैर्भक्तानां पालको दुष्टनाशनः सर्वव्यापी पूर्णकामोऽनेकब्रह्माण्डनायकः मुनीनामप्यगम्यस्त्वं मनोवागनिरूपितः इति स्तुत्वा च नत्वा च सम्पूज्य बालरूपिणं गजाननं प्रयातोऽसौ कृत्वा प्रदक्षिणां मुहुः अदितेर्बालकं गृह्य लालयित्वा स्तनं ददा आश्चर्यं मानसायात प्रसन्ना निजमन्दिरम् प्रणम्य कश्यपं सर्वं वृत्तान्तं समभाषत स विस्मितो ब्रवीच्चेना मयं तु परमेश्वरः लीलाविग्रहवान्मन्ये मानुषं देहमाश्रितः अत्यद्भुतानि चान्यानि कर्माण्येष करिष्यति देवासुरैरशक्यानि द्रष्टव्यानि प्रसादतः अस्मिन् भक्तिर्दृढा कार्या जनैरात्महितेप्सुभिः अस्मिन् भक्तिर्दृढा कार्या जनैरात्महितेप्सुभिः इति श्रीगणेशपुराणे क्रीडाखण्डे नक्रमोक्षणं नाम 8मोऽध्यायः।